अथ श्रीमन्नारायणीयम् विंशतितमम् दशकम् वृषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नीध्रराजा दुदितो हि नाभिः त्वाम् दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यैकृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वम् राज्ञस्वतुल्यम् सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्याम् त्वमंशतो भूरिषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारम् निधाय नाभिः सह मेरुदेव्या तपोवनम् प्राप्य भवन्निषेवी गतः किलानन्दपदम् पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन द्व्यदथा सुवर्षम् जितेन्द्रदत्ताम् कमनीम् जयन्तीम् अथोद्वहन्नात्ममरताशयोऽपि अजीजनस्तत्र शतन्तनूजान् एषाम् क्षितीशो भरतोऽग्रजन्मा न वा भवन्योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्यो तमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्य मानः विकारहीनो विचचार कृत्स्ना महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्याम् चिरञ्चरन्नाप्यपरम् स्वरूपम् दवाहृताङ्गः कुटकाचले त्वम् तापान्ममापा कुरुवातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनन्नाम विंशतितमम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकविंशतितमम् दशकम् जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजि शर्वेण मन्त्रनुधिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्राश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुम् भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिषेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेष ललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुम् भजे त्वाम् रम्ये हृदीचि खलु रम्यकनाम्नि वर्षे
तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलमत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रिययाथरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठहरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। याम्यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुधिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनि वह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयञ्च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। सर्वैर्ध्रुवादिभिरुडुप्रुकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन्। पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरन्धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरु जुष्टं भजे हरगदान् गुरुगेहनाथ। इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।